राजोवाच प्रियव्रतो भागवत आत्मा रामः कथं मुने गृहे रमत यन्मूलः कर्मबन्धः पराभवः न नूनं मुक्तसङ्गानां तादृशानां महामुने गृहेष्वभिनिवेशोऽयं पुंसां भवितुमर्हति महतां खलु विप्रर्षे उत्तमश्लोकपादयोः छाया निर्वृतचित्तानां न कुटुम्बे स्पृहा मतिः संशयोऽयं महान् ब्रह्मन् दारागारसुतादिषु सक्तस्य यत्सिद्धिरभूत्कृष्णे च मतिरच्युता। श्रीशुक उवाच बाढमुक्तं भगवत उत्तमश्लोकस्य श्रीमच्चरणारविन्दमकरन्दरस आदित आवेशितचेतसो भागवतपारमहंस्यदयितः कथञ्चिदन्तराय विहताम् शिवतमां पदवीन्न प्रायेण हि हिन्वन्नास्ते यर्हि वावसराजपुत्रः प्रियव्रतः परमभागवतो नारदस्य चरणोपसेवयाञ्जसा वगतपरमार्थसत्तत्त्वो ब्रह्मसत्रेण दीक्षिष्यमाणो वनितलपरिपालनायां नातप्रवरगुणगणैकान्तभाजनतया स्वपित्रोपामन्त्रितो भगवती वासुदेव एवाव्यवधानसमाधियोगेन समावेशितसकलकारकक्रियाकलापो नैवाभ्यनन्दत् यदपि तदप्रत्याम्नातव्यं तदधिकरण आत्मनोऽन्यस्मादसतो यदा पराभवमन्वीक्षमाणः अथः भगवानादिदेव एतस्य गुणविसर्गस्य परिबृंहणानुध्यानेन व्यवसितसकलजगदभिप्राय आत्मयो निरखिलनिगमनिजजनपरिवेष्टितः स्वभवनादवततार तत्र तत्र गगनतल उडुपतिरिव विमानावलिभिरनुपथममरपरिवृढैरभिपूज्यमानः पथि पथि च वरूथशः सिद्धगन्धर्वसाध्यचारणमुनिगणैरुपगीयमानो गन्धमादनद्रोणीमवभासयन्नुपससर्प तत्र हवायेनं देवर्षिः हंसयानेन पितरं भगवन्तम् हिरण्यगर्भमुपलम्भमानः सहसैव सह पिता पुत्राभ्याम् अवहिताञ्जलिरुपतस्थे भगवानपि भारत तदुपनीतार्हणः सूक्तवाकेन अतितरामुदितगुणगणावतारसुविजयः प्रियव्रतमादिपुरुषस्तं सदयः सावलोक इति होवाच। ब्रह्मोवाच निबोधता तेदमृतं ब्रवीमि मासूयितुं देवमर्हस्य मेयम् अहं भवस्ते तत एष महर्षिर्वहाम सर्वे विवशा यस्य दिष्टम् न तस्य कश्चित्तपसा विद्यया वा न योगवीर्येण मनीषया वा नैवार्थधर्मैः परतस्वतो वा कृतं विहन्तुं तनुभृद्विभूयात् भवाय नाशाय च कर्म कर्तुं शोकाय मोहाय सदा भयाय सुखाय दुःखाय च देहयोगमव्यक्तदिष्टं जनताङ्गधत्ते यद्वाचितन्त्यां गुणकर्मनामभिस्वदामभिर्वत्स वयं सुयोजिताः सर्वे वहामो बलिमीश्वराय प्रोतानसीवद्विपदे चतुष्पदः ईशावसृष्टं शवरुन्ध्वहेङ्गदुःखं सुखं वा गुणकर्मसङ्गात् आस्थाय यत्तद्यदयुङ्क्तनाथश्चक्षुष्मतान्धा इव नीयमानाः मुक्तोऽपि तावद्बिभ्रयात् स्वदेहमारब्धमश्नन्नभिमानशून्यः यथोपयातं प्रतियातनिद्रः किन्त्वन्यदेहाय गुणान्न वृङ्क्ते भयं प्रमत्तस्य वनेष्वपि स्याद्यतो वसन्ते सह षट्सपत्नाः जितेन्द्रियस्यात्मरतेर्बुधस्य गृहाश्रमः किन्नु करोत्यवद्यम् यः षट्सपत्नान् विजिगीषमाणो गृहेषु निर्विद्ययतेत पूर्वम् युद्धेत दुर्गाश्रित ऊर्जितारीन् क्षीणेषु कामं विचरेद्विपश्चित् त्वन्त्वब्जनाभाङ्घ्रिसरोजकोशदुर्गाश्रितो निर्जितषट्सपत्नः
भुङ्क्ष्वेह भोगान् पुरुषातिसृष्टान् विमुक्तसङ्गः प्रकृतिं भजस्व। श्रीशुक उवाच इति समभिहितो महाभागवतो भगवतस्त्रिभुवनगुरोरनुशासनमात्मनो लघुतयावनतशिरोधरो बाढमिति स बहुमानमुवाह। भगवानपि मनुना यथा वदुपकल्पितापचितिः प्रियव्रतनारदयोरनिमिषमभिसमीक्षमाणयोरात्मसमवस्थानम् वाङ्मनसोः क्षयमव्यवहितमगमत् मनुरपि परेणैवेत्थं समभिसन्धितमनोरथः सुरर्षिवरानुमतेनात्मजमखिलधरामण्डलस्थितिगुप्तया आस्थायाति विषयविषमविषजलाशयादुपरराम इति हवावस जगतीपतिरीश्वरेच् छयाधिनिवेशितकर्माधिकारोऽखिलजगद्बन्धध्वंसनपरानुभावस्य भगवत आदिपुरुषस्याङ्घ्रियुगलानवरतध्यानानुभावेन परिरन्धितकषायाशयावदातोऽपि मानवर्धनो महतां महीतलमनुशशास। अथ च दुहितरं प्रजापतेर्विश्वकर्मण उपयेमे बर्हिष्मतीन्नाम तस्यामुहवा आत्मजानात्मसमानशीलगुणकर्मरूपवीर्योदारान् दशभावयां बभूव कन्यां यवीयसीमूर्जस्वतीन्नाम आग्नेध्रैध्मजिध्वयज्विबाहुमहावीरहिरण्यरेतस्घृतपृष्ठसवनमेधातिथिवीतिहोत्रकवय इति सर्व एवाग्निनामानः एतेषां कविर्महावीरः सवन इति त्रय आसन्नूर्ध्वरेतसः तात्मविद्यायामर्भकभावादारभ्य कृतपरिचयाः पारमहंस्यमेवाश्रममभजन् तस्मिन्नुह वा उपशमशीलाः परमर्षयः सकलजीवनिकायावासस्य भगवतो वासुदेवस्य संसारभीतानां चरणभूतस्य श्रीमच्चरणारविन्दाविरतस्मृतिविगलितपरमभक्तियोगानुभावेन परिभावितान्तर्हृदयाधिगते भगवति सर्वेषां भूतानामात्मभूते प्रत्यगात्मन्येव तादात्म्यमविशेषेण समीयुः। अन्यस्यामपि भार्यायां त्रयः पुत्रा आसन् उत्तमस्तापसो रैवत इति मन्वन्तराधिपतयः एवमुपशमायनेषु स्वतनयेष्वथ जगतीपतिर्जगतीमर्बुदान्येकादशपरिवत्सराणामव्याहताखिल पुरुषकारसारभूतदोर्दण्डयुगलापीडितकोदण्डमौर्वीगुणस्तनितविरमितधर्मप्रतिपक्षो बर्हिष्मत्याञ्चानुदिनमेधमानः प्रमोदप्रसरणपोषणव्रीडाप्रमुषितहासावलोकरुचिरक्ष्वेलनादिभिः पराभूयमानविवेको नवबुध्यमान इव महामना बुभुजे यावदवभासयति सुरगिरिमनुपर्याक्रमन् भगवानादित्यो वसुधातलमर्धेनैव प्रतपति अर्धेनैवाच्छादयति तदा हि भगवदुपासनो पचितातिपुरुषप्रभावस्तदनभिनन्दन् समजवेन रथेन ज्योतिर्मयेन रजनीमपि दिनं करिष्यामीति सप्तकृत्वस्तरणिमनुपर्याक्रामत्सद्वितीय इव पतङ्गः यावा इह तद्रथचरणनेमिकृतपरिखास्ताः सप्तसिन्धवासन्यत एव कृताः सप्तभुवोद्वीपाः जम्बूप्लक्षशाल्मलिकुशक्रौञ्चशाकपुष्करसंज्ञातेषां परिमाणं पूर्वस्मादुत्तरोत्तरे यथा संख्यं द्विगुणेन बहिः समन्तत उपकृप्ताः लवणोदयिक्षुरसोदसुरोदघृतोदक्षीरोदधिमण्डोदशुद्धोदाः सप्तजलधयः सप्तद्वीपपरिखा अभ्यन्तरद्वीपसमाना एकैकशो यथानुपूर्वं सप्तस्वपि बहिर्द्वीपेषु पृथक् पृथक् परित उपकल्पिताः तेषु जम्बादिषु बर्हिष्मतीपतिरनुवृत्तानात्मजान् आग्नेध्रैध्मजिह्वयज्विबाहुहिरण्यरेतो घृतपृष्ठमेधातिथिवीतिहोत्रसंज्ञान्
यथा सङ्ख्यमेकैकस्मिन्नेकमेकमेवाधिपतिं विदधे दुहितरमूर्जस्वतीन्नामोशनसे प्रायच्छद्यस्यामासीद्देवयानी नाम काव्यसुता नैवं विधः पुरुषकार उरुक्रमस्य पुंसान् तदङ्घ्रिरजसा जितषड्गुणानाम् चित्रं विदूरविगतः सकृदाददीत यन्नामधेयमधुना स जहाति बन्धम् स एवमपरिमितबलपराक्रम एकदा तु देवर्षिचरणानुसेवया नुपतितगुणविसर्गसंसर्गेण निवृत्तमिवात्मानम् मन्यमान आत्तनिर्वेद इदमाह अहो असाध्वनुष्ठितम् यदभिनिवेशितोऽहमिन्द्रियैरविद्याविरचितविषमविषयान्धकूपे तदलमलं मनुष्यवनिता विनोदमृगं मान् धिग्धिगिति गर्हयाञ्चकार परदेवताप्रसादाधिगतात्मप्रत्यवमर्शनपरिनिर्वृतः स्वपुत्रेभ्य इमाङ्गां यथादायं विभज्य भुक्तभोगाञ्च महिषीम् मृतकमिव सह महाविभूतिमपहाय स्वयम् निहितनिर्वेदो हृदि गृहीतरुचिरहरिविहारानुभावो भगवतो नारदस्य पदवीमनुससार तस्य हवायेते श्लोकाः प्रियव्रतकृतं कर्म को नु कुर्याद्विनेश्वरम् यो नेमिनिं नैरकरोच्छायाङ्घ्रन् सप्तवारिधीन् भूसंस्थानं कृतं येन सरिद्गिरिवनादिभिः सीमा च भूतनिर्वृत्यै द्वीपे द्वीपे विभागशः भौमं दिव्यं मानुषं च महित्वं योगकर्मजम् यश्चक्रे निरयौपम्यं पुरुषानुजनप्रियः श्रीशुक उवाच एवं पितरि सन्निवृत्ते तदनुशासने वर्तमान आग्निध्रो जम्बुद्वीपौकसः प्रजा औरसवद्धर्मानवेक्षमाणः पर्यगोपायत् स कदाचित् पितृलोककामः सुरवरवनिता क्रीडाचलद्रोण्याम् भगवन्तं विश्वसृजां पतिमाहृतपरिचर्योपकरण आत्मैकाग्र्येण तपसाराधयां बभूव एतदुपलभ्य भगवानादिपुरुषः सदसि गायन्तीम् पूर्वचित्तिन्नामाप्सरसमभियापयामास सा च तदाश्रमोपवनमतिरमणीयविधनी बिडबिटपिटपनिकपुटलता कुटिलरूढस्थलविहङ्गममिथुनैः प्लाव्यमानश्रुतिभिः प्रतिबोध्यमानसलिलकुक्कुटकारण्डवकलहंसादिभिर्विचित्रमुपकूजिता मलजलाशयरूढकमलाकरम् उपबभ्राम तस्याः सुललितपदविन्यासगतिविलासेनानुपदम् खणखणायमानरुचिरचरणाभरणस्वनमुपाकर्ण्य नरदेवकुमारः समाधियोगेनामीलितनयननलिनमुकुलयुगलमीषद्विकास्याचष्ट तामेवाविदूरे विलोक्य मधुकरीमिव सुमनस उपजिघ्रन्तीम् दिविजमनुजमनोनयनाः लाददुघैर्गतिविहारविनयविलोकनसुस्वराक्षरावयवैर्मनसि कुसुमायुधस्य विदधतीं विवरम् निजमुखविगलितमदासवामोदमदान्धमधुकरनिकरोपरोधेन द्रुतपदविन्यासवल्गुस्पन्दनस्तनकलशकबरहाररशनान् देवीम् तदवलोकनेन विधृतावसरस्य भगवतो मकरध्वजस्य वशमुपनीतो जडवदिति होवाच आग्निध्र उवाच का त्वञ्चिकीर्षसि च किं मुनिवर्यशैले मायासि किं भगवतः परदेवतायाः विज्ये बिभर्षि धनुषी सुहृदात्मनोऽर्थे किं वा मृगान् मृगयसे विपिने प्रमत्तान् बाणाविमौ भगवतः शतपत्रपत्रौ शान्तावपुङ्खरुचिरावतितिग्मदन्तौ कस्मै युयुङ्क्षसि वने विचरन्न विद्मः क्षेमाय नो जडधियान् तव विक्रमोऽस्तु शिष्या इमे भगवतः परितः पठन्ति गायन्ति सामसरहस्यमजस्रमीश
युष्मच्छिखाविलुलिताः सुमनोभिवृष्टिः सर्वे भजन्तृषिगणा इव वेदशाखाः वाचं परञ्चरणपङ्कजतित्तिरीणां ब्रह्मन्नरूपमुखरीं शृणुमोऽद्य तुभ्यम् लब्धा कदम्बरुचिराङ्कविटङ्कबिम्बे यस्यामला तु परिधिः क्व च वल्कलाते किं सम्भृतं रुचिरयोर्द्विजशृङ्गयोस्ते मध्ये कृशो वहसि यत्र दृशीश्रिते मे पङ्कोरुणः सुरभिरात्मविषाण ईदृग्येनाश्रमं सुभगमे सुरभीकरोषि लोकं प्रदर्शय सुहृत्तमतावकं मे यत्रत्य इत्थमुरसावयवावपूर्वौ अस्मद्विधस्य मनोन्नयनो बिभर्षि बह्वद्भुतं सरसहाससुधाञ्च वक्त्रे कावात्मवृत्तिरदनाद् बहिरङ्गभाति विष्णोः कलास्य निमिषन्मकरौ च कर्णौ उद्विग्नमीनयुगलं द्विजपङ्क्तिशोभिचासन्नभृङ्गनिकरं सर उन्मुखन्ते योऽसौ त्वया करसरोजहतः पतङ्गो दिक्षु भ्रमन् भ्रमत ए जयते क्षिणीते युक्तन्नते स्म वरवक्रजटावरूथं कृष्णो नीलो हरति लम्पटयेष नीवीम् रूपं तपोधनतपश्चरतां तपोघ्नं ह्येतत्तु केन तपसा भवतेह लब्धम् चर्तुं तपोर्हसि मया सह मित्रमह्यं किं वा प्रसीदसि स वै भवभावनो मे न त्वां त्यजामि दयितान् द्विजदेवदत्तं यस्मिन्मनोदृगपि वा न वियाति लग्नम् मां चारुशृङ्गार्हसि नेतुमनुव्रतन्ते चित्तं यतः प्रतिसरन्तु शिवाः सचिव्यः श्रीशुक उवाच इति ललनानुनयाति विशारदो ग्राम्यवैदग्ध्यया परिभाषया तां विबुधवधूमिति स भाजयामास सा च ततस्तस्य वीरयूथपतेर्बुद्धिशीलरूपविद्यावयश्रियौदार्यैः पराक्षिप्तमनास्तेन सहायुतायुतपरिवत्सरोपलक्षणम् कालञ्जम्बुद्वीपपतिना भोगान् बुभुजे तस्यामुहवा आत्मजान् स राजवर्याग्निध्रो नाभिकिं पुरुषहरिवरशैलावृतरम्यकहिरण् मय कुरु भद्रवश्वकेतुमालसंज्ञान्नवभावयां बभूव सा सूत्वा तु पुत्रान्नवानुवत्सरं गृह एवापहाय पूर्वचित्तिर्भूय एवाजन्देवमुपतस्थे आग्निध्रसुतास्ते मातुरनुग्रहादौत्पत्तिकेनैव संहननबलोपेताः पित्रा विभक्तात्मतुल्यनामानि यथा भागं जम्बूद्वीपवर्षाणि बुभुजुः आग्निध्रो राजपुत्रस्तामप्सरसमेवानुदिनमभिमन्यमानस्तस्याः सलोकतां श्रुतिभिरवरुन्धन् ईजे यत्र पितरो मादयन्ते सम्परेते पितरि नवभ्रातरो मेरुदुहितॄर्मेरुदेवीम् प्रतिरूपामुग्रदंष्ट्रीं लतां रामां श्यामान्नारीं भद्रां देवीमिति संज्ञा नवोदवहन् श्रीशुक उवाच नाभिरपत्यकामो प्रजया मेरुदेव्या भगवन्तं यज्ञपुरुषमवहितात्मा यजत तस्य हवावश्रद्धया शुद्धभावेन यजतः प्रवर्गेषु प्रचरत्सु द्रव्यदेशकालमन्त्रत्विग्दक्षिणाविधानयोगोपपत्या दुरधिगमोऽपि भगवान् भागवतवत्सलतया सुप्रीत आत्मानमपराजितं निजजनाभिप्रायार्थविधित्सया गृहीतहृदयो हृदयङ्गमम् मनोनयनानन्दनाभिरामावयवमाविश्चकार अथ हतमाविष्कृतभुजयुगलद्वयं हिरण्मयम् पुरुषविशेषं कपिशकौशेयाम्बरधरमुरसी विलसच्छ्रीवत्सललामं दरवरवनरुहवनमालास्फूर्जामृतमणिगणप्रवरादिभिरुपलक्षितम् स्फुटकिरणप्रवरमणिमयमुकुटकिरीटकुण्डलकटककटिसूत्रहारकेयूरनूपुराद्यङ्गभूषणविभूषितम् ऋत्विक्सदस्य गृहपतयो धना इवोत्तमम् धनमुपलभ्य स बहुमानमर्हणेनावनतशीर्षाण उपतस्थुः अर्हसि मुहुरर्हत्तमार्हणमस्माकम्
अनुपथानान्नमो नम इत्येतावदेव सदुपशिक्षितं कोऽर्हति पुमान् प्रकृतिगुणव्यतिरेकमतिरनीश ईश्वरस्य प्रकृतिपुरुषयोः परस्यार्वाक्तनमतिर्नामरूपाकृतिभिर्निरूपणम् सकलजननिकायवृजिननिरसनशिवतमप्रवरगुणगणैकदेशकथनादृते परिजनानुरागविरचितस्तवलवसं शब्दसलिलकिसलयतुलसीदूर्वाङ्कुरैरपि संभृतया सपर्यया किल परमपरितुष्यसि अथानयापि भगवत इज्ययोरुसंभारभरया न समुचितमर्थमिहोपलभामहे आत्मत एव अनुसवनमञ्जसा व्यतिरेकेणानुबोभूयमाना शेषपुरुषार्थस्वरूपस्य किन्तु नाथ आशिष आशासानानामेतदभिसंराधनमात्रं भवितुमर्हति तद्यथा बालिशानां स्वयमात्मनः श्रेयः परमविदुषाम् परमपुरुषप्रबलतरकरुणया स्वमहिमानं चापवर्गाख्यमुपकल्पयिष्यन् स्वयत्नोपचित एवेतरवदिहोपलक्षितः अथार्हयामः परं ह्यर्हत्तमयर्हि बर्हिषिराजर्षेर्वरदर्शभो भगवान् निजपुरुषे क्षणविषय आसीत् असङ्गनिशितज्ञानानलविधूताशेषमलानां भगवत्स्वभावानामात्मारामाणां मुनीनामनवरतपरिगणितगुणगणा परममङ्गलायतनकथनोऽसि अथ कथञ्चित् स्खलनक्षुत्पतनजृम्भणदुःखस्थानादिषु विवशानां न श्रीमच्चरणारविन्दस्मरणाय ज्वरमरणदशायामपि सकलकश्मलनिरसनानि तव गुणकृतनामधेयानि वचनगोचराणि भवन्तु किञ्चायं राजर्षिरपत्यकामः प्रजां भवादृशीमाशासन ईश्वरमाशिषाम् स्वर्गापवर्गयोरपि भगवन्तमुपधावति प्रजायामर्थप्रत्ययो धनदमिवाधनः फलीकरणं को वा ईहते अपराजित अपराजितया मायया नवसितपदध्यानव यावृतमतिः विषमविषयावृतप्रकृतिरनुपासितमहच्चरणः यदुहवाव पुनरदभ्रकर्तरिह समाहूतः तदर्थधियां मन्दानान्नस्तद्देवहेलनं देवार्हसि साम्येन सर्वात्मना प्रतिवोढुमविदुषाम् इति निगदेनाभिष्टूयमानो भगवान् निमिषर्षभो वर्षधराभिवन्दितचरणः सदयमिदमाह श्रीभगवानुवाच अहो बताहं ऋषयो भवद्भिरवितथगीर्भिर्वरमसुलभमभियाचितो यदमुष्य आत्मजो मया सदृशो भूयादिति ममाहमेवाभिरूपः कैवल्यादथापि ब्रह्मवादो न मृषा भवितुमर्हति ममैव हि मुखं यद्विजदेवकुलं तत आग्निध्रिये क्षेत्रेऽहं कलयावतरिष्यामि आत्मतुल्यमनुपलभमानः इति निशामयन्त्या मेरुदेव्याः पतिं समभिधायान्तर्दधे भगवान् बर्हिषि तस्मिन्येवं विष्णुरात भगवन् परमर्षिभिः प्रसादितो नाभेः प्रियचिकीर्षया तदवरोधजने मेरुदेव्याञ्च धर्मान् दर्शयितु कामो वातरशनानां श्रमणानां ऋषीणामूर्ध्वमन्थिनां शुक्लया तनुवा अवततार श्रीशुक उवाच अथ तमुत्पत्त्यैवाभिव्यज्यमानभगवल्लक्षणम् साम्योपशमवैराग्यैश्वर्यमहाविभूतिभिरनुदिनमेधमानानुभावम् प्रकृतयः प्रजा ब्राह्मणा देवताश्चावनितलसमवनायातितराञ्जगृधुः तस्य हवा इत्थं वर्ष्मणा वरीयसा बृहच्छ्लोकेन ओजसा बलेन श्रिया यशसा वीर्यशौर्याभ्यां च पिता ऋषभ इति दृकन्नाम चकार यस्य हीन्द्रस्पर्धमानो भगवान् वर्षे नववर्ष तदवधार्य भगवान् ऋषभदेवो योगेश्वरः प्रहस्यात्मयोगमायया स्ववर्षमञ्जनाभन्नामाभ्यवर्षीत्
नाभिस्तु यथाभिलषितं सुप्रजास्त्वमवरुध्य प्रमोदभरविह्वलो गद्गदाक्षरया गिरा स्वैरं गृहीत नरलोकधर्मम् भगवन्तं पुराणपुरुषं मायाविलसितमतिर्वत्सतातेति सानुरागमुपलालयं परान्निर्वृतिमुपगतो विदितानुरागः पौरप्रकृतिजनपदानां राजा नाभिरात्मजं समयसेतु रक्षायामभिषिच्य ब्राह्मणेषूपनिधाय सह मेरुदेव्या विशालायां प्रसन्ननिपुणेन तपसा समाधियोगेन नरनारायणाख्यं भगवन्तं वासुदेवमुपासीनः कालेन तन्महिमानमवाप यत्र पाण्डवे यश्लोकावुदाहरन्ति को नु तत्कर्म राजर्षेर्नाभेरन्वाचरेत् पुमान् अपत्यतामगाद्यस्य हरिः शुद्धेन कर्मणा ब्रह्मण्योऽन्यः कुतो नाभेर्विप्रा मङ्गलपूजिताः यस्य बर्हिषि यज्ञेशं दर्शयामासुरोजसा अथ स भगवान् ऋषभः स्ववर्षं कर्मक्षेत्रमनुमन्यमानः प्रदर्शितगुरुकुलवास उपलब्धवरैर्गुरुभिरनुज्ञातो गृहमेधिनान् धर्माननुशिक्षमाणो जयन्त्यामिन्द्रदत्तायामुभयलक्षणम् धर्मं समाम्नायाम्नातमभियुञ्जन्नात्मजानामात्मसमानानां शतं जनयामास येषां खलु स महायोगी भरतो ज्येष्ठः श्रेष्ठगुणः आसीत् येनेदं वर्षं भारतमिति व्यपदिशन्ति तमनुकुशावर्त इलावर्तो ब्रह्मावर्त आर्यावर्तो मलयकेतुर्भद्रसेन इन्द्रस्पृक्विदर्भः कीकट इति प्रधानाः कविर्हरिरन्तरिक्षः प्रबुद्धः पिप्पलायनः आविर्होत्रोऽथ द्रुमिलश्चमसः करभाजनः इति भागवतधर्मदर्शना नवमहाभागवतास्तेषाम् चरितं भगवन्महिमोपबृंहितम् वसुदेवनारदसंवादरूपम् उपशमायमानमुपरिष्टाद्वर्णयिष्यामः यवीयां स एकाशीतिर्जायन्ते याः पितुरादेशकरा महाशालीना महाश्रोत्रिया यज्ञशीलाः कर्मश्रद्धा ब्राह्मणा बभूवुः भगवान् ऋषभसंज्ञ आत्मतन्त्रस्वयन् नित्यनिवृत्तानर्थपरम्परः केवलानन्दानुभव ईश्वर एवं विपरीतवत्कर्माण्यारभमाणः कालेनानुगतं धर्ममाचारेणोपशिक्षयन्नतद्विद्वांसमुपशान्तो मैत्रः कारुणिको धर्मार्थयशः प्रजानन्दामृता विरोधेन गृहेषु लोकान् नियमयत् यच्छीर्षण्याचरितं तदनुवर्तते लोकः यदपि स्वविदितं सकलं धर्मं ब्राह्मं गुह्यं ब्राह्मणैर्दर्शितमार्गेण सामादिभिरुपायैर्जनतामह अनुशशास द्रव्यदेशकालवयश्रद्धर्त्विग्विविधोद्देशोपचितैः सर्वैरपि क्रतुभिर्यथोपदेशं शतकृत्व इयाज भगवता ऋषभेण परिरक्षमाण एतस्मिन् वर्षे न कश्चन पुरुषो वाञ्छत्य विद्यमानमिवात्मनोऽन्यस्मात् कथञ्चन किमपि कर्हिचिदपेक्षते भर्तर्यनुसवनविजृम्भितस्नेहातिशयमन्तरेण स कदाचिदटमानो भगवान् ऋषभो ब्रह्मावर्तं ब्रह्मर्षिप्रवरसभायां प्रजानान् निशामयन्तीनाम् आत्मजान् अवहितात्मनः प्रश्रयप्रणयभरं सुयन्त्रितानप्युपशिक्षयन्निति होवाच ऋषभ उवाच नायं देहो देहभाजान् नृलोके कस्तत्कामानर्हति विड्भुजां ये तपो दिव्यं ह्यर्हथ येन सत्वं शुद्ध्येद्यस्मात् ब्रह्मसुखं ह्यनन्तम् महत्सेवान्द्वारमाहुर्विमुक्तेस्तमोद्वारं योषितां सङ्गिसङ्गम् महान्तस्ते समचित्ताः प्रशान्ता विमन्यवः सुहृदः साधवो ये वा मयीशे कृतसौहृदार्था जनेषु देहं भरवार्तिकेषु
गृहेषु जायात्मजरातिरासु न प्रीतियुक्ता यावदर्थाश्च लोके नूनं प्रमत्तः कुरुते कर्मदीनो यदिन्द्रियप्रीतय आवृणोति न साधु मन्ये यत आत्मनो यमसन्नपि क्लेशद आसदेहः पराभवस्तावदबोधजातो यावन्न जिज्ञासत आत्मतत्त्वम् तावत्क्रियास्तावदिदं मनो वै कर्मात्मकं येन शरीरबन्धः एवं मनः कर्मवशं प्रयुङ्क्त अविद्ययात्मन्यवधीयमाने प्रीतिर्न यावन्मयि वासुदेवेन मुच्यते देहयोगेन तावत् यदानुपश्यत्य यथा गुणेहां स्वार्थे प्रमत्तः सहसा विपश्चित् गतस्मृतिर्विन्दति तत्र तापान् आसाद्य मैथुन्यमगारमग्न्यः पुंसस्त्रिया मिथुनी भाव एष तयोर्मिथो हृदयग्रन्थिमाहुः यतो गृहक्षेत्रसुताप्तवित्तैर्जनस्य मोहोऽयमहं ममेति यदात्मनो हृदयग्रन्थिरस्य कर्मानुबन्धो दृढमाश्लथेत तदा जनः सम्परिवर्तमानो मुक्तः परं यात्यतिहाय हेतुम् हरौ गुरौ मयि भक्त्यानुवृत्त्या वितृष्णया द्वन्द्वतितिक्षया च सर्वत्र जन्तोर्व्यसनावगत्या जिज्ञासया तपसेहानिवृत्त्या मत्कर्मभिर्मत्कथया च नित्यं मत्पादसङ्गाद्गुणकीर्तनान्मे निर्वैरसाम्योपशमेन पुत्राजिहासया देहगेहात्मबुद्धेः अध्यात्मयोगेन विविक्तसेवया प्राणेन्द्रियात्माभिजयेन सम्यक् सच्छ्रद्धया ब्रह्मचर्येण शश्वतसम्प्रमादेन जयेन वाचाम् सर्वत्र मद्भावविचक्षणेन ज्ञानेन विज्ञानविराजितेन योगेन धृत्युद्भवसत्त्वयुक्तो लिङ्गं व्यपोहेत् कुशलोऽहमाख्यम् कर्माशयं हृदयग्रन्थिबन्धम् अविद्यया सादितम् अप्रमत्तः अनेन योगेन यथोपदेशं सम्यग्व्यपोह्यो परमेत योगात् पुत्रांश्च शिष्यांश्च पिता गुरुर्वा मल्लोककामो मदनुग्रहार्थः इत्थं विमन्युरनुशिष्यादतज्ञान्न योजयेत् कर्मसु कर्ममूढान् कं योजयन्मनुजोऽर्थं लभेत निपातयन्नष्टदृशं हि गर्ते लोकस्वयं श्रेयसि नष्टदृष्टिर्योऽर्थान् समीहेत निकामकामः अन्योन्यवैरं सुखलेशहेतोरनन्तदुःखं च न वेदमूढः कस्तं स्वयं तदभिज्ञो विपश्चिद् अविद्यायामन्तरे वर्तमानम् दृष्ट्वा पुनस्तं सघृणः कुबुद्धिं प्रयोजयेदुत्पथकं यथान्धम् गुरुर्न स स्यात् स्वजनो न स स्यात् पिता न स स्याज्जननी न सा स्यात् दैवन्न तत्स्यान् नृपतिश्च स स्यान्न मोचयेद्यः समुपेतमृत्युम् इदं शरीरं मम दुर्विभाव्यं सत्त्वं हि मे हृदयं यत्र धर्मः पृष्ठे कृतो मे यदधर्म आरादतो हि मां वृषभं प्राहुरार्याः तस्माद्भवन्तो हृदयेन जाताः सर्वे महीयां सममुं सुनाभम् अक्लिष्टबुद्ध्या भरतं भजध्वं शुश्रूषणं तद्भरणं प्रजानाम् भूतेषु वीरुद्भ्य उदुत्तमा ये सरीसृपास्तेषु सुबोधनिष्ठाः ततो मनुष्याः प्रवरास्ततोऽपि गन्धर्वसिद्धा विबुधानुगा ये देवासुरेभ्यो मघवान् प्रधानो दक्षादयो ब्रह्मसुताश्च तेषाम् भवः परः सोऽथ विरिञ्च वीर्यः समत्परोऽहं द्विजदेवदेवः न ब्राह्मणैस्तुलये भूतमन्यत् पश्यामि विप्रात् किमतः परन्नु यस्मिन् नृभिः प्रहुतं श्रद्धयाहमश्नामि कामन्न तथाग्निहोत्रे धृतास्तनूरुषतिर्मे पुराणिर्येनेह सत्त्वं परमं पवित्रम् शमोदमः सत्त्वमनुग्रहश्च तपस्तितिक्षानुभवश्च यत्र मत्तोऽप्यनन्तात् परतः परस्मात् स्वर्गापवर्गाधिपतेर्न किञ्चित् येषां किमु स्यादितरेण तेषामकिञ्चनानां मयि भक्तिभाजाम् सर्वाणि मध्यष्ण्यतया भवद्भिश्चराणि भूतानि सुता ध्रुवाणि
सम्भावितव्यानि पदे पदे वो विविक्तदृष्टिस्तदुतार्हणं मे मनोवचो दृक्करणैर्हितस्य साक्षात्कृतं मे परिबर्हणं हि विना पुमान्येन महाविमोहकृतान्तपाशान्न विमोक्तुमीशः। श्रीशुक उवाच स एव मनुषा स्यात्मजान् स्वयमनुशिष्टानपि लोकानुशासनार्थं महानुभावः परमसुहृद्भगवान् वृषभापदेश उपशमशीलानाम् उपरतकर्मणाम् महामुनीनां भक्तिज्ञानवैराग्यलक्षणं पारमहंस्यधर्ममुपशिक्षमाणः स्वतदयं शतज्येष्ठम् परमभागवतं भगवज्जनपरायणं भरतं धरणीतलपरिपालनायाभिषिच्य स्वयं भवन एव उर्वरितशरीरमात्रपरिग्रह उन्मत्त इव गगनपरिधानः प्रकीर्णकेश आत्मन्यारोपिता हवनीयो ब्रह्मावर्तात् प्रवव्राज जडान्धमूकबधिरपिशाचोन्मादकवदवधूतवेषोऽभिभाष्यमाणोऽपि जनानां गृहीतमौनव्रतस्तूष्णीं बभूव तत्र तत्र पुरग्रामदुर्गाकरखेटखर्वटशिबिरव्रजघोषसार्थगिरिवनाश्रमादिष्वनुपदमवनिचरापसदैः परिभूयमानो मक्षिकाभिरिव वनगजस्तर्जनताडनावमेहननिष्ठीवनग् ग्रावशकृद्रजप्रक्षेपणपूतिवात दुरुक्तैस्तदविगणयन्नेवासत्संस्थान एतस्मिन् देहोपलक्षणे सदपदेश अभयानुभवस्वरूपेण स्वमहिमावस्थानेन समवरोपिताहं ममाभिमानत्वादखण्डितः पृथिवीमेकचरः परिबभ्राम अतिसुकुमारकरचरणो रसस्थलविपुलबाह्वं सकलवदनाद्यवयवविन्यासः प्रकृतिसुन्दरस्वभावः समुखो नवनलिनदलायमानशिशिरतरचार्वरुणायतनयनसदृशशसुभगकपोलकर्णकण्ठनासो विगूढस्मितवदनमहोत्सवेन पुरवनितानां मनसि कुसुमशरमुपदधानः परागवलम्बमानकुटिलजटिलालककपिलकेशभूरिभारो वधूतमलिननिजशरीरेण ग्रहगृहीत इवादृश्यत यर्हि वावस भगवान् लोकमिमं योगस्याद्धा प्रतीपमिवाचक्षाणस्तत्प्रतिक्रियाकर्मबीभत्सितमिति व्रतमाजगरमास्थितः शयान एवाश्नाति पिबति खादत्यवमेहति हसति सचेष्टमानोच्चरितादिग्धोद्देशः तस्य हयः पुरेशसुरभिसौगन्ध्यो वायुस्तन्देशम् दशयोजनं समन्तात् सुरभीचकार एवं गोमृगकाकचर्यया व्रजं स्तिष्ठन्नासीनः शयानः काकमृगगोवच्चरति पिबति खादत्यवमेहति स्म इति नानायोगचर्याचरणो भगवान् कैवल्यपतिऋषभोऽधिगतपरममहानन्दानुभव आत्मनि सर्वेषां सुतानामात्मभूते भगवति वासुदेवे आत्मनोऽव्यवधानेनानन्तरोदरभावेन सिद्धसमस्तार्थैः परिपूर्णो योगैश्वर्याणि वैहायसमनोजवान्तर्धानपरकायप्रवेशदूरग्रहणादीनि यदृच्छयोपगतानि नाञ्जसा हृदयेनाभ्यनन्दत् राजोवाच नूनं भगवन्नात्मरामाणां योगसमीरितज्ञानावभर्जितकर्मबीजानामैश्वर्याणि पुनः क्लेशदानि भवितुमर्हन्ति यदृच्छयोपगतानि शुक उवाच सत्यमुक्तं किन्त्विह वा एके मनसो विस्रम्भमनवस्थानस्य घटकिराट इव न सङ्गच्छन्ति तथोक्तं न कुर्यात् कस्यचित् सख्यं मनसि ह्यनवस्थिते यद्विस्रम्भाच्चिराच्चीर्णं च स्कन्दतपैश्वरम् नित्यं ददाति कामस्य छिद्रन्तमनुयेरयः योगिनः कृतमैत्रस्य पत्युर्जायेव पुंश्चली
कामो मन्युर्मदो लोभः शोकमोहभयादयः कर्मबन्धश्च यन्मूलः स्वीकुर्यात् को नु तद्बुधः अथैवमखिललोकपालललामो विलक्षणो जडवदवधूतवेषभाषाचरितैरविलक्षितभगवत्प्रभावो योगिनां साम्पराय विधिमनुशिक्षयन् स्वकलेवरम् जिहासुरात्मन्यात्मानमसं व्यवहितमनर्थान्तरभावेनान्वीक्षमाण उपरतानुवृत्तिरुपरराम तस्य हवा एवं मुक्तलिङ्गस्य भगवतऋषभस्य योगमायावसानो देह इमान् जगतीमभिमानाभासेन चङ्क्रममाण एकदा तुकाङ्कटकर्णाटकाद्दक्षिणकर्णाटकान् देशान् यदृच्छयोपगतः कुटचाचलोपवने आस्य कृताश्मकवल उन्माद इव मुक्तमूर्धजो संवीत एव विचचार अथ समीरवेगविधुतवेणुनिर्घर्षणजातो दावानलस्तद्वनमाले लिहानः सहते न ददाह यस्य किलानुचरितमुपाकर्ण्यकाङ्कटकर्णाटकानां दक्षिणकर्णाटकानां राजार्हनामोपशिक्ष्य कलावधर्म उत्कृष्यमाणे भवितव्येन विमोहितः स्वधर्मपथमकुतो भयमपहाय कुपथम् पाखण्डमसमञ्जसन्निजमनीषया मन्दः सम्प्रवर्तयिष्यते येन हवा कलौ मनुजापसदा देवमाया विमोहिताः स्वविधिनियोगशौचाचारविहीना देवहेलनादीन्यपव्रतानि निजेच्छया गृह्णाना अस्नानाना च मनाशौचकेशोल्लुञ्चनादीनि कलिना धर्मबहुलेनोपहत धियो ब्रह्मब्राह्मणयज्ञपुरुषलोकविदूषकाः प्रायेण भविष्यन्ति तैरपि ह्यर्वाक्तनया निजलोकयात्रयान्धपरम्परयात एवानास्थास्तमस्यन्धे स्वयमेव प्रपतिष्यन्ति अयमवतारो रजसोपप्लुतकैवल्योपशिक्षणार्थस्तस्यानुगुणान् श्लोकान् गायन्ति अहो भुवः सप्तसमुद्रवत्या द्वीपेषु वर्षेष्वधिपुण्यमेतत् गायन्ति यत्रत्यजना मुरारेः कर्माणि भद्राण्यवतारवन्ति अहो नुवंशो यशसा वदातः प्रय्यव्रतो यत्र पुमान् पुराणः कृतावतारः पुरुषः स आद्यश्चचारधर्मं यदकर्म हेतुम् कोऽन्वस्य काष्ठामपरोऽनुगच्छेन्मनोरथेनाप्यभवाय योगी यद्योगमायां स्पृहयन्त्युदस्तां महत्तमायेन कृतप्रयत्नाः इति हस्म सकललोकदेवब्राह्मणगवाम् परमगुरोर्भगवतऋषभाख्यस्य विशुद्धाचरितम् पुंसां समस्तदुश्चरिताभिहरणम् परममहामङ्गलायनमिदमनु श्रद्धयोपचितयानुशृणोत्याश्रावयत्यवहितो भगवति तस्मिन् वासुदेवे एकान्ततो भक्तिरनयोरपि समनुवर्तते यस्यामेव कवय आत्मानमविरतविविधवृजिनसंसारपरितापोपतप्यमानमनुसवनम् नापयन्तस्तयैव परया निर्वृत्या ह्यापवर्गिकमात्यन्तिकम् परमपुरुषार्थमपि स्वयमासादितन्नैवाद्रियन्ते भागवतत्वेनैव परिसमाप्तसर्वार्थाः राजन्पतिर्गुरुरलं भवतान् यदूनां देवप्रियः कुलपतिः क्व च किङ्करो वः अस्त्वेवमङ्गभगवान् भजतां मुकुन्दो मुक्तिं ददाति कर्हिचित्स्मन भक्तियोगम् नित्यानुभूतनिजलाभनिवृत्ततृष्णः श्रेयस्य तद्रचनया चिरसुप्तबुद्धेः लोकस्य यः करुणया भयमात्मलोकमाख्यान्नमो भगवते ऋषभाय तस्मै श्रीशुक उवाच भरतस्तु महाभागवतो यदा भगवता वनितलपरिपालनाय सञ्चिन्तितस्तदनुशासनपरः पञ्चजनीं विश्वरूपदुहितरमुपयेमे तस्यामुहवात्मजान् कात्स्न्येनानुरूपानात्मनः
पञ्चजनयामास भूतादिरिव भूतसूक्ष्माणि सुमतिम् राष्ट्रभृतं सुदर्शनमावरणं धूम्रकेतुमिति आञ्जनाभन्नामैतद्वर्षं भारतमिति यत आरभ्य व्यपदिशन्ति स हि बहुविन्महीपतिः पितृपितामहवधुरुवत्सलतया स्वे स्वे कर्मणि वर्तमानाः प्रजाः पर्यपालयत् ईजे च भगवन्तं यज्ञपुरुषं क्रतुभिरुच्चावचैः श्रद्धया हिताग्निरग्निहोत्रदर्शपूर्णमासचातुर्मास्य पशुसोमानां प्रकृतिविकृतिभिरनुसवनं चातुर्होत्रविधिना सम्प्रचरत्सु नानायोगेषु विरचिताङ्गक्रियेषु अपूर्वम् यत्तत्क्रियाफलं धर्माख्यं परब्रह्मणि यज्ञपुरुषे सर्वदेवतालिङ्गानां मन्त्राणामर्थनियामकतया साक्षात्कर्तरि परदेवतायां भगवती वासुदेव एव भावयानः आत्मनैपुण्यमृदितकषायो हविष्वध्वर्युभिर्गृह्यमाणेषु स यजमानो यज्ञभाजो देवास्तान् पुरुषावयवेष्वध्यभावयत् एवं कर्मविशुद्धिविशुद्धसत्त्वस्यान्तर्हृदय आकाशशरीरे ब्रह्मणि भगवति वासुदेवे महापुरुषोपलक्षणैः श्रीवत्सकौस्तुभवनमालारिदरगदादिभिरुपलक्षिते निजपुरुषहृदुल्लिखितेनात्मनात्मनि पुरुषरूपेण विरोचमाने उच्चैस्तरां भक्तिरनुदिनमेधमा नरया जायत एवं वर्षायुतसहस्रपर्यन्तावसानावसितकर्मनिर्वाणावसरोऽधिभुज्यमानम् स्वतनयेभ्यो रिक्तं पितृपैतामहं यथादायं विभज्य स्वयं सकलसम्पन्निकेतात् स्वनिकेतनात् पुलहाश्रमं प्रवव्राज यत्र हवाव भगवान् हरिरद्यापि तत्रत्यानां निजजनानां वात्सल्येन सन्निधाप्यते इच्छारूपेण यत्राश्रमपदान्युभयतो नाभिभिर्दृशच्चक्रैश्चक्रनदी नाम सरित्प्रवरा सर्वतः पवित्रीकरोति तस्मिन् वाव किल स एकः पुलहाश्रमोपवने विविधकुसुमकिसलयतुलसिकाम्बुभिः कन्दमूलफलोपहारैश्च समीहमानो भगवत आराधनम् विविक्त उपरत विषयाभिलाष उपहृतोपशमः परान्निर्वृतिमवाप तथैवमविरतपुरुषपरिचर्यया भगवती प्रवर्धमानानुरागभारहृतहृदयशैथिल्यः प्रहर्षवेगेनात्मन्युद्भिद्यमानरोमपुलककुलकः औत्कण्ठ्यप्रवृत्तप्रणयबाष्पनिरुद्धावलोकनयनोभिरेमे एवं निजरमणारुणचरणारविन्दानुध्यानेनो पचितभक्तियोगपरिप्लुतपरमाह्लादगभीरहृदयावगाढधिषणः तामपि क्रियमाणां भगवत्सपर्यान्न सस्मार इत्थं धृतभगवद्व्रत ऐणाजिनवाससानुसवनाभिषेकार्द्रकपिशकुटिलजटाकलापेन च विरोचमानः सूर्यर्चा भगवन्तं हिरण्मयं पुरुषम् उज्जिहाने सूर्यमण्डलेऽप्युपतिष्ठन्नेतदुहोवाच परो रजाः सवितर्जातवेदो वेदस्य गर्भो मनसेदञ्जजान स्वरेतसादः पुनराविश्य चष्टेऽहं सङ्गृध्राणामृषभं सङ्गृणीमः श्रीशुक उवाच एकदा तु महानद्यां कृताभिषेकनैगमिकावश्यको ब्रह्माक्षरमभिगृणानो मुहूर्तत्रयम् उदकान्त उपविवेश तत्र तदा राजन्हरिणी पिपासया जलाशयाभ्याशमेकैवोपजगाम तया पेपीयमाने उदके तावदेवा विदूरेण नदतो मृगपतेरुरुनादो लोकत्रयभयङ्कर उदपतत् तमुपश्रुत्य सा मृगवधूः प्रकृतिविक्लवा चलितनिरीक्षणा सुतरामपि हरिभयाभिनिवेशव्यग्रहृदया पारिप्लवदृष्टिरगततृषातिभयात् सहसोच्चक्राम
तस्या उत्पतन्त्या अन्तर्वत्न्या उरुभया वगलितो योनिगतो गर्भस्रोतसि निपपात तत्प्रस्रवणोत्सर्पणभयखेदातुरा स्वगणैर्वियुज्यमाना कस्याञ्चिद्दर्यां कृष्णसारसती निपपात चाथ ममार तन्त्वेण कुणकं कृपणं स्रोतसा चोह्यमानमभिवीक्ष्यापविद्धबन्धुम् बन्धुरिवानुकम्पया राजर्षिर्भरत आदाय मृतमातरमेणमाश्रमपदमानयत् तस्य हवा कुणक उच्चैस्तरान् तस्मिन् कृतनिजाभिमानस्या हरहस्तत् पोषणपालनप्रीणनलालनानुध्यानेनात्मनियमाः सहयमाः पुरुषपरिचर्यादय एकैकशः कतिपयाहर्गणेन वियुज्यमानाः किल सर्व एवोदवसन् अथेदमाह अहो बतायं हरिणकुणकः कृपण ईश्वररथचरणपरिभ्रमणरयेण स्वगणसुहृद्बन्धुभ्यः परिवर्जितः शरणं च मोपसादितो मामेव मातृपितृभ्रातृज्ञातिभ्योऽधिकं गोपायनं मन्यमानो नान्यं कञ्चन वेदमय्येवातिविस्रब्धश्चात एव मया मत्परायणस्य पोषणपालनप्रीणनलालनमप्यनसूयेनानुष्ठेयम् शरण्योपेक्षादोषविदुषा नूनं ह्यार्याः साधव उपशमशीलाः कृपणसुहृद एवं विधार्थे स्वस्थान् गुरुतरानुपेक्षन्ते इति कृतानुषङ्ग आसनस्नानाशनशयनाटनस्थानादिषु सह मृगजहुना स्नेहानुबद्धहृदय आसीत् कुसुमकुशसमित्पलाशफलमूलोदकादीन्या हरिष्यमाणो वुकसालावृकादिभ्यो भयमाशङ्कमानः सह हरिणकुणकेन वनमाविशति पथि पथि च मुग्धभावेन तत्र तत्र विषक्तमतिप्रणयभारहृदयः कार्पण्यात् स्कन्धेनोद्वहति एवमुत्सङ्गे उरसि चावधायोपलालयन् परमामवापमुदम् क्रियायान्निर्वर्त्यमानायामन्तराल उत्थायोत्थाय यदैनमभिचक्षीत तर्हि वावसवर्षपतिः प्रकृतिस्थेन मनसा तस्मै हाशिष आशास्ते स्वस्ति स्याद्वत्सते सर्वत इति अन्यदा तु भृशमुद्विग्नमना नष्टद्रविण इव कृपणः सकरुणमतिरतितर्षेण हरिणकुणकविरहविह्वलहृदयसन्तापस्तमनुशोचन् किल कश्मलं महदभिरम्भित इति होवाच अपिबत स वै कुपणेन बालको मृतहरिणीसुतोः ममानार्यस्य शठकितवमतेरकृतसुकृतस्य कृतविस्रम्भ आत्मप्रत्ययेन तदविगणयन् स्वजन इवागमिष्यति अपि क्षेमेणास्मिन्नाश्रमोपवने षष्पाणि चरन्तं देवगुप्तं द्रक्ष्यामि अपि न वृकः सालावृकोऽन्यतमो वा नैकचरो जक्षति निम्लोचति भगवान् सकलजगत्क्षेमोदयस्त्रय्यात्माद्यापि न मम मृगवधून्यास आगच्छति अपि स्विदकृतसुकृतं मामागत्य सुखयिष्यति हरिणराजकुमारो विविधरुचिरदर्शनीय निजमृगदारकविनोदैरसन्तोषं स्वानामपनुदत् श्वेलिकया मां मुधा समाधिना मीलितदृशम् प्रेमसंरम्भेण चकितमागत्य पृषत अपरुषविषाणाग्रेण लुठति आसादितः विषिबर्हिषि दूषिते मयोपालब्धो भीतभीतः सपद्युपरतरभसऋषिकुमारवदवहितकरणकलापास्ते किं वा अरे आचरितं तपस्तपस्विन्यानया यदियमवनिः सविनयकृष्णसारतनयतनुतरसुभग शिवतमखरखुरपदपङ्क्तिभिर्द्रविणविधुरातुरस्य कृपणस्य मम द्रविणपदवीं सूचयन्त्यात्मानं सर्वतः कृतकौतुकं द्विजानां स्वर्गापवर्गकामानां देवयजनं करोति अपि स्विदसौ भगवानुडुपयेनं मृगपतिभयान् मृतमातरम् मम मृगबालकं स्वाश्रमपरिभ्रष्टमनुकम्पया
कृपणजनवत्सलः परिपालयति येष ते हरिणकुणकोपनिधिर्मया गुप्त इति किं वा आत्मजविश्लेषज्वरदावदहनशिखाभिरुपतप्यमानहृदयस्थलनलिनम् मामुपसृतो मृगीतनयः शिशिरशान्तानुरागगुणितनिजवदनसलिलामृतमयगभस्तिभिः स्वधयति इति चैव मघटमानमनोरथाकुलहृदयो मगदारकाभासेन स्वप्रारब्धकर्मणा योगारम्भणतो विभ्रंशितः स योगतापसो भगवदाराधनलक्षणाच्च कथमितरथा जात्यन्तर एण कुणके आसङ्गः साक्षान्निःश्रेयसप्रतिपक्षतया प्राक् परित्यक्तदुस्त्यज हृदयाभिजातस्य तस्यैव मन्तराय विहतयोगारम्भणस्य राजर्षेर्भरतस्य तावन्मृगार्भकपोषणपालनप्रीणनलालनानुषङ्गेणा विगणयत आत्मानमहिरिवाखुबिलम् दुरतिक्रमः कालः करालरभस आपद्यत तदानीमपि पार्श्ववर्तिनमात्मजम् बन्धुमिवानुशोचन्तमभिवीक्षमाणो मृग एवाभिवेशितमना विसृज्य लोकमिमम् सह मृगेण कलेवरमनुस्मृतजन्मानुस्मृतिरितरवन्मृगशरीरमवाप तत्रापि हवा आत्मनो मृगत्वकारणम् भगवदाराधनसमीहानुभावेनानुस्मृत्य भृशमनुतप्यमान आह अहो कष्टं भ्रष्टोऽहमात्मवत्तानुपथात् यद्विमुक्तसमस्तसङ्गस्य विविक्तपुण्यारण्यशरणस्यात्मवतः आत्मनि सर्वेषामात्मनां भगवति वासुदेवे तदनुश्रवणमननसङ्कीर्तनानुस्मरणाभियोगेनाशून्यसकलयामेन कालेन समावेशितं समाहितं कार्त्स्न्येन मनः तत्तु पुनर्ममा बुधस्य रागान् मृगसुतमनुपरिसुस्राव एवं निगूढनिर्वेदो विसृज्य मृगीं मातरम् पुनर्भगवत्क्षेत्रमुपशमशीलमुनिगणदयितम् शालग्रामं पुलस्त्य पुलहाश्रमं कालञ्जरात् प्रत्याजगाम तस्मिन्नपि कालं प्रतीक्षमाणः सङ्गाच्च भृशमुद्विग्न आत्मसहचरः शुष्कपर्णतृणवीरुधा वर्तमानो मृगत्वनिमित्तावसानमेव गणयन् मृगशरीरम् तीर्थोदकक्लिन्नमुत्ससर्ज श्रीशुक उवाच अथ कस्यचिद्विजवरस्याङ्गिरसप्रवरस्य शमदमतपस्वाध्यायाध्ययनत्यागसन्तोषतितिक्षा प्रश्रयविद्यानसूयात्मज्ञानानन्दयुक्तस्यात्मसदृशः श्रुतशीलाचाररूपौदार्यगुणा नवसोदर्याङ्गजाः बभूवुः मिथुनं च यवीयस्यां भार्यायां यस्तु तत्र पुमांस्तं परमभागवतं राजर्षिप्रवरम् भरतमुत्सृष्टं मृगशरीरं चरमशरीरेण विप्रत्वं गतमाहुः तत्रापि स्वजनसङ्गाच्च भृशमुद्विजमानो भगवतः कर्मबन्धविध्वंसनश्रवणस्मरणगुणविवरणेन चरणारविन्दयुगलम् मनसा विदधत आत्मनः प्रतिघातमाशंसमानो भगवदनुग्रहेणानुस्मृतः स्वपूर्वजन्मावलिरात्मानमुन्मत्तजडबधिररूपेण दर्शयामास लोकस्य तस्यापि हवात्मजस्य स विप्रः पुत्रस्नेहानुबद्धमना समावर्तनात् संस्कारान्यथोपदेशं विदधान उपनीतस्य च पुनः शौचाचमनादीन् कर्मनियमाननभिप्रेतानपि समशिक्षयद् अनुशिष्टेन हि भाव्यं पितुः पुत्रेणेत्यसदाग्रहः स चापि तदुह पितृसन्निधावेव सध्रीचीनमिव करोति छन्दांस्यध्यापयिष्यन् सह व्याहृतिभिः सप्रणवशिरस्त्रिपदीम् सावित्रीं ग्रैष्मवासन्तिकान्मासानधीयमानमप्यसमवेतरूपं ग्राहयामास एवं स्वतनुजे आत्मन्यनुरागावेशितचित्तः
शौचाध्ययनव्रतनियमकुर्वनलशुश्रूषणाद्यौपकुर्वाणकानि कर्माण्यतदभियुक्तान्यपि समनुशिष्टेन भाव्यमित्यसदाग्रहः पुत्रमनुशशास पिता स्वयं तावदनधिगतमनोरथः कालेन प्रमत्तेन स्वयं गृहे प्रमत्त उपसंहृतः अथ यवीयसी द्विजसती स्वगर्भजातमिथुनं सपत्न्यामुपन्यस्य स्वयमनुसंस्थया पतिलोकमगात् पितर्युपरते भ्रातर एनमतत्प्रभावविदस्त्रय्याम् विद्यायामेव पर्यवसितमतयो न परविद्यायाम् जडमतिरिति भ्रातरमनुशासननिर्बन्धान्यवृत्सन्त स च प्राकृतैर्द्विपदपशुभिरुन्मत्तजडबधिरेत्यभिभाष्यमाणो यदा तदनुरूपाणि प्रभाषते कर्माणि च स कार्यमाणः परेच्छया करोति विष्टितो वेतनतो याञ्चया वा यदृच्छया चोपसादितमल्पं बहुमृष्टं कदन्नं वाभ्यवहरति परन्नेन्द्रियप्रीतिनिमित्तम् नित्यनिवृत्तदुःखस्वसिद्धविशुद्धानुभवानन्दस्वात्मलाभाधिगतः सुखदुःखयोर्द्वन्द्वनिमित्तयोरसम्भावितदेहाभिमानः शीतोष्णवातवर्षेषु वृष इवानावृताङ्गः पीनः संहननाङ्गस्थण्डिलसंवेशनानुन्मर्दनानुन्मज्जनेन रजसा महामणिरिवानभिव्यक्तब्रह्मवर्चाः कर्पटावृतकटिरुपवीतेनोरुमषिणा द्विजातिरिति ब्रह्मबन्धुरिति संज्ञयाज्ञजनावगतो विचचार यदा तु परत आहारं कर्म वेतनत ईहमानः स्वभ्रातृभिरपि केदारकर्मणि निरूपितस्तदपि करोति किन्तु न समं विषमं न्यूनमधिकमिति वेद कणपिण्याकफलीकरणकुल्माषस्थालीपुरेशादीन्यप्यमृतवदारोचयति अथ कदाचिद्वृषलीपतिर्भद्रकाल्यै पुरुषपशुमालभतापत्यकामः तस्य हदैव विमुक्तस्य पशोः पदवीं तदनुचराः परिधावन्तो निशिनिशीथसमये तमसावृतायामनधिगतपशव आकस्मिकेन विधिना केदारान्वीरासनेन मृगवराहादिभ्यः संरक्षमाणमाङ्गिरसप्रवरसुतमपश्यन् अथ तयेन मनवद्यलक्षणमवमृश्यतेन भर्तुः कर्मनिष्पत्तिं मन्यमाना बद्ध्वा रशनया चण्डिकागृहमुपनिन्युर्मुदा विकसितवदनाः अथ पणयस्तं स्वविधिनाभिषिच्याहतेन वाससाच्छाद्य भूषणानुलेपस्रक्तिलकादिभिरुपस्कृतं भुक्तवन्तम् धूपदीपमाल्यलाजकिसलयाङ्कुरफलोपहारोपेतया वैशसंस्थया महता गीतस्तुतिमृदङ्गपणवघोषेण च तम् पुरुषपशुं भद्रकाल्याः पुरत उपवेशयामासुः अथ वृषलराजपणिः पुरुषपशोरसृगासवेन देवीम् भद्रकालीं व्यक्ष्यमाणस्तदभिमन्त्रितमसिमतिकरालन्निशितमुपाददे इति तेषां वृषलानां रजस्तमः प्रकृतीनां धनमदरजसोत्सिक्तमनसां भगवत्कलाङ्गिरसकुलम् कदर्थीकृत्योत्पथेन स्वैरं विहरतां हिंसाविहाराणां कर्मातिदारुणं यद्ब्रह्मभूतस्य साक्षाद्ब्रह्मर्षिसुतस्य निर्वैरस्य सर्वभूतसुहृदः सूनायामप्यनभिमतस्यालम्भनम् तदुपलभ्य ब्रह्मतेजसातिदुर्विषहेण दन्दह्यमानेन वपुषा सहसोच्चचालसैव देवी भद्रकाली भृशममर्षरोषावेशरभसविलसितभ्रु रुकुटिविटपकुटिलदंष्ट्रारुणे क्षणाटोपातिभयानकवदना हन्तु कामे वेदं सहाट्टहासमतिसंरम्भेण विमुञ्चति उत्पत्त्यपापीयसान्दुर्भावानान्तेनैवासिना वृक्नशीर्ष्णां गलात्स्रवन्तमसृगासवमत्युष्णं सहगणैर्निपीयाति पानमदविह्वलोच्चैस्तरां स्वपार्षदैः
सहजगौ ननर्तविजहार च शिरः कन्दुकलीलया। एवमेव खलु महदभिचारातिक्रमः कार्त्स्न्येनात्मने फलति। न वा एतद्विष्णुराताद्भुतं यदसम्भ्रमः स्वशिरश्छेदन आपतितेऽपि विमुक्तदेहाद्यात्मभावसुदृढहृदयग्रन्थीनां सर्वसत्त्वसुहृदात्मनां निर्वैराणां साक्षाद्भागवतो निमिषारिवरायुधेन प्रमत्तेन तैस्तैर्भावैरभिरक्ष्यमाणानां तत्पादमूलम् अकुतो भयम् आश्रितानां भागवतपरमहंसानां। श्रीशुक उवाच अथ सिन्धुसौ वीरपतेरहूगणस्य व्रजत इक्षुमत्यास्तटे नद्या भगवन्तं कपिलऋषिं द्रष्टुं कस्मिंश्चिदाश्रमे स्थितम्। तत्कुलपतिना शिबिकावाहकपुरुषान्वेषणसमये दैवेनोपसादितः स द्विजवर उपलब्धयेष पीवा युवा संहननाङ्गः खरवद्धुरं वोढुमलमिति पूर्वविष्टिगृहीतैः सह गृहीतः प्रसभमतदर्ह उवाह शिबिकां सहि महानुभावः। यदा हि द्विजवरस्य युगमात्रावलोकानुगतेर्न समा पुरुषगतिस्तदा विषमगतायां स्वशिबिकायां रहूगण उपधार्य पुरुषानधिवहत आहहे वोढारः साध्वतिक्रमत किमिति विषममोह्यते यानमिति। अथ त ईश्वरवचः सोपालम्भमुपाकर्ण्य तुर्याच्छङ्कितमनसस्तं विज्ञापयाम्बभूवुः न वयन्नरदेव प्रमत्ता भवन्नियमानुपथाः साध्वेव वहामो यमधुनैव नियुक्तोऽपि न द्रुतं व्रजति नानेन सह वोढुमिह वयं पारयाम इति। सांसर्गिको दोष एव नूनमेकस्यापि सर्वेषां संसर्गिणां भवितुमर्हतीति निशम्य कृपणं वचो राजा रहूगण उपासितवृद्धोऽपि निसर्गेण बलात्कृत ईषदुत्थितमन्युरविस्पष्टब्रह्मतेजसञ्जातवेदसमिव रजसा तमसा वृतमतिराह अहो कष्टं भ्रातर्व्यक्तमुरुपरिश्रान्तो दीर्घमध्वानमेक एव ऊहितवान् सुचिरन्नातिपीवा नातिसंहननाङ्गोचरसोपद्रुतो भवान् सखे नो एवापर एते सङ्घट्टिनः इति बहुविप्रलब्धोऽप्यविद्यया विहितद्रव्यगुणकर्माशयस्वचरमकलेवर अवस्तुनि संस्थानविशेषे अहं ममेत्यनध्यारोपितमिथ्या प्रत्ययो ब्रह्मभूतस्तूष्णीं शिबिकामुवाह अथ पुनः स्वशिबिकायां विषमगतायां प्रकुपित उवाच रहूगणः किमरे त्वं जीवन्मृतोऽसि मां कदर्थीकृत्य भर्तृशासनमतिचरसि प्रमत्तस्य ते करोमि चिकित्सां दण्डपाणिरिव जनताया यथा प्रकृतिं स्वां भजिष्यसि इति। एवं बह्वबद्धमभिभाषमाणं नरदेवाभिमानिनं रजसा तमसानुवृद्धेन मदेन तिरस्कृता शेषभगवत्प्रियनिकेतं पण्डितमानिनं स भगवान् ब्राह्मणो ब्रह्मभूतः सर्वभूतसुहृदात्मा योगेश्वरचर्यायान्नातिव्युत्पन्नमतिं मयमान इव विगतस्मय इदमाह। ब्राह्मण उवाच त्वयोदितं व्यक्तमविप्रलब्धं भर्तुः समे स्याद्यदि वीरभारः गन्तुर्यदि स्यादधिगम्यमध्वापि वेति चासौ न विदां प्रवादः स्थौल्यं कार्श्यं व्याधय आधयश्चक्षुतृड्भयं कलिरिच्छा जरा च निद्रारतिर्मन्युरहं मदश्च देहेन जातस्य हिमेन सन्ति जीवन्मृतत्वन्नियमेन राजन्नाद्यन्तवद्यद्विकृतस्य दृष्टम् स्वस्वामिभावो ध्रुव एष यत्र तर्ह्यच्युते सावितिकृत्य योगः विशेषबुद्धेर्विवरं मनाक्व पश्यामि यन्न व्यवहारतोऽन्यतत् कैश्वरस्तत्र किमीशितव्यम् अथापि राजन् करवाम किन्ते उन्मत्तमत्तजडवत्स्वसंस्थां गतस्य मे वीरचिकित्सितेन
अर्थः कियान् भवता शिक्षितेन स्तब्धप्रमत्तस्य च पिष्टपेशः। श्रीशुक उवाच एतावदनुवादपरिभाषया प्रत्युदीर्य मुनिवर उपशमशील उपरतानात्म्यनिमित्तमुपभोगेन कर्मारब्धं व्यपनयन् राजयानमपि तथोवाह। स चापि पाण्डवेयसिन्धुसौ वीरपतिस्तत्त्वजिज्ञासायाम् सम्यक् श्रद्धयाधिकृताधिकारस्तद्हृदयग्रन्थिविमोचनम् द्विजवच आश्रित्य बहुयोगग्रन्थमतं त्वरयावरुह्य शिरसा पादमूलमुपगतः क्षमापयन् विगतनरदेवस्मय उवाच। रहूगण उवाच कस्त्वन्निगूढश्चरसि द्विजानां बिभर्षि सूत्रं कतमोऽवधूतः कस्यासि कुत्रत्य इहापि कस्मात् क्षेमाय नश्चेदसि नोत शुक्लः। नाहं विशङ्के सुरराजवज्रान्न त्र्यक्षशूलान्न यमस्य दण्डात् नाग्न्यर्कसोमानिलवित्तपास्त्राच्छङ्के भृशं ब्रह्मकुलावमानात् तद्ब्रूह्य सङ्गो जडवन्निगूढविज्ञानवीर्यो विचरस्य पारः। वचांसि योगग्रथितानि साधो नः क्षमन्ते मनसा विभेत्तुम् अहं च योगेश्वरमात्मतत्त्वविदां मुनीनां कपिलं गुरुं वै प्रष्टुं प्रवृत्तः किमिहारणं यत्साक्षाद्धरिं ज्ञानकलावतीर्णम् स वै भवाल्लोकनिरीक्षणार्थमव्यक्तलिङ्गो विचरत्यपि स्वित् योगेश्वराणां गतिमल्पबुद्धिः कथं विचक्षीत गृहानुबद्धः। दृष्टश्रमः कर्मत आत्मनो वै भर्तुर्गन्तुर्भवतश्चाद्य मन्ये यथा श्रुतो दानयनादिभावाः समूलदृष्टो व्यवहारमार्गः। स्थाल्यग्नितापात्पयसो हि तापस्तत्तापतस्तण्डुलगर्भरन्धिः देहेन्द्रियास्वाशयसन्निकर्षात्तत्संसृतिः पुरुषस्यानुरोधात् शास्ताधिगोप्ता नृपतिः प्रजानां यः किङ्करो वै न पिनष्टिपिष्टम् स्वधर्ममाराधनमच्युतस्य यदीहमानो विजहात्यघौघम् तन्मे भवान्नरदेवाभिमानमदेन तुच्छीकृतसत्तमस्य कृषिष्टमैत्रीन्दृशमार्तबन्धो ययातरेयं सदवध्यानमंहः न विक्रिया विश्वसुहृत्सखस्य साम्येन वीताभिमतेस्तवापि महद्विमानात् स्वकृताद्धिमादृग्धक्षत्यदूरादपि शूलपाणिः। ब्राह्मण उवाच अकोविदः कोविदवादवादान् वदस्यथो नातिविदां वरिष्ठः न सूरयो हि व्यवहारमेनं तत्त्वावमर्शेन सहामनन्ति तथैव राजन्नुरुगार्हमेधविता न विद्योरुविजृम्भितेषु न वेदवादेषु हि तत्त्ववादः प्रायेण शुद्धोऽनुचकास्ति साधु न तस्य तत्त्वग्रहणाय साक्षाद्वरीयसीरपि वाचः समासन् स्वप्ने निरुक्त्या गृहमेधिसौख्यन्न यस्य हेयानुमितं स्वयं स्यात् यावन्ननो रजसा पुरुषस्य सत्त्वेन वा तमसा वानुरुद्धम् चेतोभिराकूतिभिरातनोति निरङ्कुशं कुशलं चेतरं वा सवासनात्मा विषयोपरक्तो गुणप्रवाहो विकृतः षोडशात्मा चित्रं पृथन्नामभिरूपभेदमन्तर्बहिष्ठः स्वपुरैस्तनोति दुःखं सुखं व्यतिमिश्रं च तीव्रं कालोपपन्नं फलमाव्यनक्ति आलिङ्ग्यमायारचितान्तरात्मा स्वदेहिनं संसृतिचक्रकूटम् तावानयं व्यवहारः सदा वै क्षेत्रज्ञसाक्ष्योर्भवति स्थूलसूक्ष्मः तस्मान्मनो लिङ्गमदो वदन्ति गुणागुणस्यास्य परावरस्य गुणानुरक्तं व्यसनाय जन्तोः क्षेमाय नैर्गुण्यमथो मनः स्यात् यथा प्रदीपो घृतवर्तिमा स्थितो स्थितिं स धूमां भजति ह्यन्यदा स्वं पदं तथा गुणकर्मानुबद्धं बहिर्मनः श्रयतेऽन्यत्र तत्त्वम्
एकादशासन्मनसोऽस्य वृत्तिराकूतयः पञ्चधियोऽभिमानाः मात्राणि कर्माणि पुरञ्च तासां वदन्ति हैकादशवीरभूमिम् गन्धाकृतिस्पर्शरसश्रवांसि विसर्गगत्यार्त्यभिजल्पशिल्पाः एकादशं स्वीकरणं ममेति मायामहं द्वादशमेकमाहुः द्रव्यस्वभावाशयकर्मकालैरेकादशामी मनसो विकाराः सहस्रशः शतशः कोटिशश्च क्षेत्रज्ञतो न मिथो न स्वतः स्युः क्षेत्रज्ञयेता मनसो विभूतिर्जीवस्य माया रचिता अनित्याः आविर्हिताश्चापि तिरोहिताश्च शुद्धो विचष्टे ह्यविशुद्धकर्तुः क्षेत्रज्ञात्मा पुरुषः पुराणः साक्षात् स्वयं ज्योतिरजः परेशः नारायणो भगवान् वासुदेवः स्वमाययात्मन् व्यवधीयमानः यथा निलस्थावरजङ्गमानाम् आत्मस्वरूपेण निविष्टयीष्टे एवं परो भगवान् वासुदेवः क्षेत्रज्ञ आत्मेदमनुप्रविष्टः न यावदेतान् तनुभृन्नरेन्द्र विधूयमायां वयुनोदयेन विमुक्तसङ्गो जितषट्सपत्नो वेदार्थतत्त्वं भ्रमतीह तावत् न यावदेतन्मन आत्मलिङ्गं संसारतापावपनञ्जनस्य यच्छोकमोहामयसङ्गलोभवैरानुबन्धं ममतां विधत्ते भ्रातृव्यमेनं त्वमदभ्रवीर्यम् उपेक्षयाप्येधितमप्रमत्तः गुरोर्हरेश्चरणोपासनास्त्रो जहिव्यलीकं स्वयमात्ममोहम् रहूगण उवाच नमो नमः कारणविग्रहाय स्वरूपतुच्छीकृतविग्रहाय नमो वधूतद्विजबन्धुलिङ्गनिगूढनित्यानुभवाय तुभ्यम् ज्वरामयार्तस्य यथा गदं सन्निदाघदग्धस्य यथा हिमाम्भः कुदेहमाना हि विनष्टदृष्टेर्ब्रह्मन् वचस्ते मृतमौषधं मे तस्माद्भवन्तं मम संशयार्थं पृच्छामि पश्चादधुना सुबोधम् अध्यात्मयोगग्रथितं पुरोक्तमाख्याहि कौतूहलचेत्सो मे यदा ह योगेश्वरदृश्यमानं क्रियाफलं सद्व्यवहारमूलम् न ह्यञ्जसा तत्त्वविमर्शनाय भवानमुष्मिन् भ्रमते मनो मे ब्राह्मण उवाच अयञ्जनो नामचलं पृथिव्यां यः पार्थिवः पार्थिवकस्य हेतोः तस्यापि चाङ्घ्र्योरधिगुल्फजङ्घाजानूरुमध्योरशिरोधरांसाः अंसे च दार्वी शिबिका च यस्यां सौवीरराजेत्यपदेशास्ते यस्मिन् भवान् रूढनिजाभिमानो राजास्मि सिन्धुष्विति दुर्मदान्धः शोच्यानि मां स्थानधिकस्तवाधिर्विष्ट्या निगृह्णन्निरनुग्रहोऽसि जनस्य गोप्तेति विकथमानो न शोभसे वृद्धसभासु दुष्टः यदीक्षितावेव चराचरस्य विदामनिष्ठां प्रभवञ्च नित्यम् तन्नामतोऽन्यद्व्यवहारमात्रं निरूप्यतां तत्क्रिययानुमेयम् एवं निरुक्तं क्षितिशब्दवृत्तम् असन्निधानं परमाणवो ये अविद्यया मनसा कल्पितास्ते येषां समूहेन कृतो विशेषः एवं कृशं स्थूलमणुर्भृद्यदसच्च सज्जीवमजीवमन्यत् द्रव्यस्वभावाशयकालकर्मणां न्याजया वैः कृतं द्वितीयम् ज्ञानं विशुद्धं परमार्थमेकमनन्तरं न बहिर्ब्रह्म सत्यम् प्रत्यक्प्रशान्तं भगवच्छब्दवाच्यं यद्वासुदेवं कवयो वदन्ति रहूगणैतत्तपसा न याति न विद्यया निर्वसनाद्गृहाद्वा न छन्दसा नोत जलाग्निसूर्यैर्विना महत्पादरजोऽभिषेकम् यत्रोत्तमश्लोकगुणानुवादः प्रस्तूयते ग्राम्यकथाविघातः निषेव्यमाणो नुदिनं मुमुक्षोर्मतिं सतीं यच्छति वासुदेवे अहं पुरा भरतो नाम राजा विमुक्तदृष्टः श्रुतसङ्गबन्धः आराधनं भगवत ईहमानो मृगो भवं मृगसङ्गाद्धतार्थः
सा मां स्मृतिर्मगदेहेऽपि वीरकृष्णार्चनप्रभवानो जहाति अथो अहं जनसङ्गाद्विमुक्तो विशङ्कमानोऽवधूतश्चरामि तस्मान्नरो सङ्गसुसङ्गजातज्ञानासि नैवेह विवृक्नसङ्गः हरिं तदीहाकथनश्रुतिभ्यां लब्धस्मृतिर्यात्यतिपारमध्वनः। ब्राह्मण उवाच दुरत्यये ध्वन्यजया निवेशितो रजस्तमः सत्त्वविभक्तकर्मदृक् स एष सार्थोऽर्थपरः परिभ्रमन् भवाटवीं याति न शर्म विन्दति यस्यामिमे षण्णरदेवदस्य वस्वार्थं विलुम्पन्ति कुनायकं बलात् गोमायवो यत्र हरन्ति सार्थकं प्रमत्तमाविश्य यथोरणं वृकाः प्रभूतवीरुतृणगुल्मगह्वरे कठोरदंशैर्मशकैरुपद्रुतः क्वचिच्च गन्धर्वपुरं प्रपश्यति क्वचिच्चासुहरोल्मुखग्रहम् निवासतो यद्रविणात्मबुद्धिस्ततस्ततो धावति भो अटव्याम् क्वचिच्च वात्योत्थितपांसु धूम्रादिशो न जानाति रजस्वलाक्षः अदृश्यझिल्लीस्वनकर्णमूल उलूकवाग्भिर्व्यथितान्तरात्मा अपुण्यवृक्षान् श्रयते क्षुधार्दितो मरीचितो यान्यभिधावति क्वचिद्वितो याः सरितोऽभियाति परस्परं खादयते निरन्नः आसाद्यदावं क्वचिदग्नितप्तो निर्विद्यते क्वच यक्षैर्हृतासुः परैर्हृतस्वः क्वच निर्विण्णचित्तः शोचन् विमुह्यन्नुपयाति कश्मलम् क्वचिच्च गन्धर्वपुरं प्रविष्टः प्रमोदते निर्वृतवन्मुहूर्तम् चलन् क्वचित् कण्टकशर्कराङ्घ्रिर्नगारुरुक्षुर्विमना इवास्ते पदे पदेभ्यन्तरवह्निनार्दितः कौटुम्बिकः क्रुध्यति वै जनाय क्वचिन्निगीर्णो जगराहिना जनो नावैति किञ्चिद्विपिनेऽपविद्धः दष्टश्मशेते क्वच दन्दशूकैरन्धोन्धकूपे पतितस्तमिस्रे कर्हि स्मचित् क्षुद्ररसान् विचिन्वंस्तन्मक्षिकाभिर्मथितो विमानः तत्रापि कृच्छ्रात् प्रतिलब्धमन्ये बलाद्विलुम्पन्त्यथ तन्ततोऽन्ये क्वचिच्च शीतातपवातवर्षप्रतिक्रियां कर्तुमनीशास्ते क्वचिन्मिथो विपणन्यच्च किञ्चिद्विक्रेयमृच्छत्युत वित्तशाठ्यात् क्वचित् क्षीणधनस्तु तस्मिन् शय्यासनस्थानविहारहीनः यावत्परादप्रतिलब्धकामः पारक्यदृष्टिर्लभते वमानम् प्रसज्जति क्वापि लता भुजाश्रयस्तदाश्रयो व्यक्तपदं द्विजस्यः क्वचित् कदाचिद्धरि चक्रतस्त्रसंसख्यं विधत्ते बककङ्कगृध्रैः तैर्वञ्चितो हंसकुलं समाविशन्नरोचयन् शीलमुपैति वानरम् तज्जातिरासेन सुनिर्वृतेन्द्रियः परस्परान्वीक्षणविस्मृतावधिः द्रुमेषु रंस्यन्सु तदारवत्सलो व्यवायदीनो विवशश्चरन्वने क्वचित् प्रमादाद्गिरिकन्दरे पतन्वल्लीं गृहीत्वा गजभीत आस्थितः ततः कथञ्चित् प्रतिमुक्त आपदः पुनश्च सार्थं प्रविशत्यरिन्दमा अध्वन्यमुष्मिन्न जया निवेशितो भ्रमञ्जनोऽद्यापि न वेद कश्चन अन्योन्यवित्तव्यतिशङ्गवृद्धवैरानुबन्धोऽधिवहन्मिथश्च अध्वन्यमुष्मिन्नुरुकृच्छ्रवित्तबाधोपसर्गैर्विहरन् विपन्नः तांस्तान् विपन्नान् सहि तत्र विहाय जातं परिगृह्य सार्थः आवर्ततेऽद्यापि न कश्चिदत्र वीराध्वनः पारमुपैति योगम् मनस्विनो निर्जितदिग्गजेन्द्रा ममेति सर्वे भुवि बद्धवैराः मृधे शयीरन्न तु तद्व्रजन्ति यन्यस्तदण्डो गतवैरोऽभियाति रहूगणत्वमपि ह्यध्वनोऽस्य सन्न्यस्तदण्डः कृतभूतमैत्रः असज्जितात्मा हरिसेवया शितज्ञानासिमादाय तरातिपारम् राजोवाच अहो नृजन्माखिलजन्मशोभनं किञ्जन्मभिस्त्वपरैरप्यमुष्मिन् न यद्धृषीकेश यशः कृतात्मनां महात्मनां वः प्रचुरः समागमः
न ह्यद्भुतं त्वच्चरणाब्जरेणुभिर्हतां हसो भक्तिरधोक्षजे मला मौहूर्तिकाद्यस्य समागमाच्च मे दुस्तर्कमूलोपहतो विवेकः नमो महद्भ्योऽस्तु नमः शिशुभ्यो नमो युवभ्यो नम आवटुभ्यः ये ब्राह्मणा गामवधूतलिङ्गाश्चरन्ति तेभ्यः शिवमस्तु राज्ञाम्। श्रीशुक उवाच इत्येवम् उत्तरामातः स वै ब्रह्मर्षिसुतः सिन्धुपतेः परमात्मसत्तत्त्वमविगणितपरमानुभावः परमकारुणिकतयोपदिश्य रहूगणेन सकरुणमभिवन्दितचरणकमलः पूर्णार्णव इव निभृतकरणोर्म्याशयो धरणीमिमां विचचार सौवीरपतिरपि सुजनसमवगतपरमात्मसत्तत्त्वः आत्मन्यविद्याध्यारोपिताम् च देहात्ममतिं विससर्ज एवं नृपभगवदाश्रितानुभावः तश्लोकान् गायन्ति आर्षभस्येह राजर्षेर्मनसापि महात्मनः नानुवर्त्मार्हति नृपो मक्षिकेव गरुत्मतः यो दुस्त्यजान्दारसुतान् सुहृद्राज्यं हृदि स्पृशम् जहौ युवैव मलवदुत्तमश्लोकलालसः यो दुस्त्यजान् क्षिसुतस्वजनार्थदारान् प्रार्थ्यां श्रियं सुरवरैः सदयावलोकैः नैच्छन् नृपस्तदुचितं महतां मधुद्विट्सेवानुरक्तमनसामभवोऽपि फल्गुः यज्ञाय धर्मपतये विधिनैपुणाय योगाय सांख्यशिरसे प्रकृतीश्वराय नारायणाय हरये नम इत्युदारङ्गायन् मृगत्वमपि यः समुदाजहार इदं भागवतसभाजितावदातगुणकर्मणो राजर्षेर्भरतस्यानुचरितं स्वस्त्ययनमायुष्यन् धन्यम् यशस्यं स्वर्ग्यमापवर्ग्यं चानुषरणोत्याख्यास्यत्यभिनन्दति चेर्वाशिषात्मन आशास्ते न काञ्चन परत इति राजोवाच यो ह वा इह बहुविधा महाभागवतत्वया भिहितः पारोक्ष्येण वचसा जीवलोकस्य भवाध्वा सह्यार्यमनीषया कल्पितविषयो नाञ्जसा व्युत्पन्नलोकसमधिगतः थ तदेव दुरवगमम् समवेतानुकूल्येन निर्दिश्यताम्। सूत उवाच सहोवाच य एष देहात्ममानिनाम् सत्त्वादिगुणविशेषविकल्पितकुशलाकुशलसमवहारविनिर्मितविविधदेहावलिभिर्वियोगसंयोगाद्यनादिसंसारानुभवस्य द्वारभूतेन षडिन्द्रियवर्गेण तस्मिन् दुर्गाध्ववदसुगमे ध्वन्या पतित ईश्वरस्य भगवतो विष्णोर्वशवर्तिन्या मायया जीवलोकोऽयं यथा वणिक्सार्थोऽर्थपरस्वदेहनिष्पादितकर्मानुभवन् श्मशानवदशिवतमायां संसाराटव्याङ्गतो नाद्यापि विफलबहुयोगसहस्रहृत्तापोपशमनीम् हरिगुरुचरणारविन्दमधुकरानुपदवीमवरुन्धे यस्यामुह वा एते षडिन्द्रियनामानः कर्मणा दस्यव इव तद्यथा पुरुषस्य धनं किञ्चित् साक्षाद्धर्मौपयिकम् बहुकृच्छ्राधिगतं यत्परमपुरुषाराधनलक्षणम् साम्परायिकमुदाहरन्ति तद्धर्म्यं धनम् दर्शनस्पर्शनश्रवणास्वादनावघ्राणसङ्कल्पसमवायेन गृहे ग्राम्योपभोगेन कुनाथस्याजितात्मनो विलुम्पन्ति अथ च यत्र कौटुम्बिकस्य दारापत्यादयो नाम्ना कर्मणा वृकसृगाला इवानिच्छतोऽपि कदर्यस्य कुटुम्बिन उरणकवत्संरक्ष्यमाणं विशतोपहरन्ति यथा ह्यनुवत्सरं कृष्यमाणमप्यदग्धबीजक्षेत्रम् पुनरावपनकाले गुल्मतृणवीरुद्भिर्गह्वरमेव भवति एवमेव गृहाश्रमः कर्मक्षेत्रं यस्मिन्न हि कर्माण्युत्सीदन्ति यदपक्वकामकरण्ड एष आवसथस्तत्र रतो दंशमशकसमापसदैर्मनुजैः
शलभशकुन्ततस्करमूषकादिभिरुपरुध्यमान बहिः प्राणः क्वचित् परिवर्तमानोऽस्मिन्नध्वन्यविद्याकामकर्मभिरुपरक्तमनसानुपपन्नार्थम् नरलोकं गन्धर्वनगरमुपपन्नमिति मिथ्यादृष्टिरनुपश्यति क्वचिच्चाशेषदोषनिषदनम् पुरुषविशेषमुपेत्य तद्वर्णगुणनिहितमतिः सुवर्णमुपादित्सत्यग्निकामकातर इवोल्मुखपिशाचम् अथ कदाचिद्गृहपानीयद्रविणाद्यनेकात्मोपजीवनाभिनिवेश एतस्यां संसाराटव्यामितस्ततः परिधावति क्वचिच्च वाच्योपमया प्रमदयारोहमारोपितस्तत्कालरजसा रजनीभूतः कुजन इव साधुमर्यादां रजस्वलाक्षो दिग्देवतादिरजस्वलमतिर्न विजानाति क्वचिदुलूकझिल्लीस्वन वदति परुषरभसाटोपम् प्रत्यक्षं परोक्षं वारिपुराजकुलनिर्भर्त्सितेनातिव्यथितकर्णमूलहृदयः स यदा दग्धपूर्वसुकृतस्तदा कारस्करकाकतुण्डाद्यपुण्यद्रुमलता विशोदपानवदुभयार्थशून्यद्रविणान् जीवन्मृतान् स्वयं जीवन्म्रियमाण उपधावति क्वचित्सकृदवगतविषयवैतथ्यस्वयं विषयाभिध्यानेन विभ्रंशितस्मृतिरत एव मरीचितोऽयप्रायां स्थानेवाभिधावति एकदात्वसत्प्रसङ्गान्निकृतमतिर्व्युदस्रोतश्चलनवदुभयतोऽपि दुःखदं पाषण्डमभियाति यदा तु परबाधयान्नमात्मनो नोपनमति तदा हि पितृपुत्रान् बालान् खलु भक्षयति क्वचिदासाद्यगृहन्दाववत्प्रियार्थविधुरमसुखोदर्कम् शोकाग्निना दह्यमानो भृशन्निर्वेदमुपगच्छति क्वचित्कालविषमितराजकुलयक्षापहृतप्रियतमधनासुर्मृतक इव विगतजीवलक्षणास्ते कदाचिन्मनोरथावगतपितृपितामहाद्यसत्सदिति स्वप्ननिर्वृतिमनुभवति क्वचिद्गृहाश्रमचोदितकर्मातिभारगिरीन् आरुरुक्षमाणो लौकिकव्यसनकर्षितमनाः कण्टकशर्कराक्षेत्रम् प्रविशन्निवसीदति क्वचिच्च दुस्सहेन कायाभ्यन्तरवह्निना गृहीतसारस्वकुटुम्बाय क्रुध्यति स एव पुनर्निद्रा जगरगृहीतोऽन्धे तमसि मग्नः शून्यारण्य इव शेते नान्यत्किञ्चन वेदशव इवापविद्धः क्वचिद्भग्नमनादष्टो दुर्जनदन्दशूकैरलब्धनिद्राक्षणो व्यथितहृदयेन क्षीयमाणविज्ञानोऽन्धकूपेऽन्धवत्पतति कर्हि स्मचित्काममधुलवान् विचिन्वन् यदा परदारपरद्रव्याण्यवरुन्धानो राज्ञा स्वामिभिर्निहतः पतत्यपारे निरये अथ च तस्मादुभयथापि कर्मास्मिन्नात्मनः संसारावपनमुदाहरन्ति यदि च मुक्तस्ततो वधाद्देवदत्त उपाछिनत्ति तस्मादपि विष्णुमित्र इत्यनवस्थितिः क्वचिच्च शीतातपवातवर्षाद्यनेकाधिदैविकभौतिकात्मीयानां दुःखानां वारणाया कल्पो दुरन्तचिन्तया विषण्णास्ते क्वचिन्मिथोऽभ्येत्य विपणिकः काकणिकामात्रमप्यपहरति किञ्चिद्धि विद्वेषमुपयाति वित्तशाठ्येन क्वचिच्च क्षीणधनशय्यासनाद्युपभोगहीनो यावदप्रतिलब्धमनोरथः परस्वादाने व्यवसितमतिस्ततोऽवमानादीनि लभते एवं वित्तव्यतिषङ्गविवृद्धवैरानुबन्धोऽपि पूर्ववासनया मिथ उद्वहतां स एवोद्वहति यत आरब्ध एष नरलोकसार्थस्तमध्वनः पारमुपदिशन्ति यदिदं योगानुशासनमेतदेव शन्तमन्ते उपशमशीला उपरतात्मान उपतिष्ठन्ति क्वापि देवमायया स्त्रिया भुजलतोपगूढः प्रस्कन्नविवेकज्ञानस्तद्विहारगृहारम्भान् कुर्वन्
तदाश्रयोऽसक्तः सुतदुहितृकलभाषितावलोकविचेष्टितापहृतहृदय आत्मानमजितात्मा पारेन्धे तमसि प्रहिणोति। कदाचिदीश्वरस्य भगवतो विष्णोश्चक्रात् परमाण्ड्वादिद्विपरार्धापवर्गकालोपलक्षणपरिवर्तनेन वयस्तरसा हरत आब्रह्मस्तम्बादीनां विशताम् वित्रस्तहृदयस्तमेवेश्वरं कालचक्रनिजायुधम् साक्षाद्भगवन्तं यज्ञपुरुषमनादृत्य पाषण्डदेवताः कङ्कगृध्रबकप्राया आर्यहंससमयपरिभूताः साकल्येनाभिधत्ते। यदा तु ताभिः पाषण्डदेवताभिरात्मवञ्चकैरुर्वञ्चितो ब्रह्मकुलं समाविशंस्तेषां शीलमुपनयनादिश्रौतस्मार्तकर्मानुष्ठानेन भगवतो यज्ञपुरुषस्याराधनमेव पुनस्तदरोचयं शूद्रकुलम् भजत्यनिगमपरिशुद्धं यस्य हि मिथुनी भावः कुटुम्बभरणं यथा वानरजातेस्तत्रापि निरवरोधः स्वैरेण विहरन्नतिकृपणबुद्धिरन्योन्यमुखनिरीक्षणादिग्राम्यकर्मणैव विस्मृतकालावधिः क्वचिद्रुमवदैहिकार्थेषु गृहेषु रंस्यन्यथा वानरस्सु तदारवत्सलो व्यवायक्षणः एवमध्वन्यवरुन्धानो मृत्युगजभयात्तमसि गिरिकन्दरप्राये पतन् कर्मवल्लीमवलम्ब्य तत आपदः कथञ्चिन्नरकाद्विमुक्तः पुनरप्येवं संसाराध्वनि वर्तमानो नरलोकसार्थमुपयाति। एतस्मिन् संसाराध्वनि नानाक्लेशोपसर्गवितते बाधित आपन्नांस्तत्र तत्र विसृज्य जातं जातमुपादाय शोचन् खिद्यन् बिभ्यन् हृष्यन् रुदन् गायन् साधुवर्जितो साधुवन एवावर्ततेऽद्यापि यत आरब्ध एष नरलोकसार्थः ह्यमध्वनः पारमुपदिशन्ति यदिदं योगानुशासनं नाम शन्तमम् न वा एतदनुरुन्धे न्यस्तदण्डा शान्तिमन्त उपशमशीला उपरतात्मान उपतिष्ठन्ति यदपि दिग्विजयिनो यज्वानो राजर्षयो नैवैतद्व्रजन्ति किन्तु मृधेशयीरन् यस्यामेव ममैवेयं महीति कृतवैरानुबन्धायां विसृज्य स्वयमुपसंहृताः यस्यामिमुपसर्गाः सुखदुःखरागद्वेषभयाभिमानप्रमादोन् मादशोकमोहमात्सर्त्येर्ष्यावमानक्षुत्पिपासाधिव्याधिजराजन्ममरणादयः